श्री गुरुभ्यो नमः। हरि ओम। सत्यं ज्ञानमनन्तं ब्रह्म शिवादिस्तुतं भजद्रूपं गोविन्दं तमचिन्त्यं हेतुम् अदोषं नमस्यामः। सूत्रांशुभिस्तमांसि युधस्य वस्तूनि यः परीक्षयते इति वर्तते। परीक्ष्यते इति न परीक्षयते। सजयति सात्यवतेयो हरिरनुवृत्तो नतः प्रेष्ठः। प्रथमसूत्रे अतः ब्रह्मजिज्ञासा इति विभागं कृत्वा भाष्यकारैः व्याख्यानं कृतम्। सूत्रस्य व्याख्यान अन्तिमभागे अबिन्दुमस्तको योऽङ्कः सूत्रतो वृत्तितोऽपि सः द्विबिन्दुमस्तकस्त्वेष बोध्योऽधिकरणाश्रितः इति श्लोकः अपि तैः रचितः अस्ति। अस्य च व्याख्यानम् एतदेव अस्ति। मया व्याख्यानमपि दृष्टं हिंदी मध्ये। सूत्र और वृत्ति से बिंदु मस्तक में जो अंक नहीं है सो अधिकरण से आश्रित होकर द्विबिंदु युक्त होता है एवं लिखितमस्ति। इतोपि स्पष्टं न भाति तस्य श्लोकस्य अर्थः। तदनन्तरं पश्यामः। ननु पूर्वत्र भूमशब्देन च जीवमभ्युपेत्य ब्रह्मशब्देनापि तमेव आह। भूम इति शब्दः अस्ति। तत्र भूमशब्देन जीवम् इति स्वीकृत्य ब्रह्मशब्देनापि तमेव वक्ति इति भाष्यकाराः वदन्ति पूर्वपक्षरीत्या। प्राक् प्राणप्रक्रियया पति जायादि प्रीति संसूचनया च तस्यैव प्रत्ययत्वात् बृहज्जाति जीव कमलासन शब्दराशिषु इति ब्रह्मशब्दस्य तत्र रूढेः इत्येतां भ्रान्तिम् अपनेतुम् आरम्भः। पूर्वं प्राणप्रक्रियया पति जायादि प्रीति संसूचनया च पति इत्यस्य भर्ता, जाया इत्यस्य भार्या, भर्ता भार्यादि प्रीति संसूचनया च तस्यैव प्रत्ययत्वात् बृहज्जाति जीव कमलासन शब्दराशिषु इति ब्रह्मशब्दस्य च तत्र रूढेः। ब्रह्मशब्दः बृहदित्यर्थे, जाति इत्यर्थे, कमलासन इत्यर्थे एवं शब्दसमूह इत्यर्थे च ब्रह्मशब्दः रूढः। तस्मात् प्रकृतेऽपि कः अर्थः स्वीकर्तव्यः इति न समीचीनतया ज्ञातुं शक्यते। एतां भ्रान्तिम् अपनेतुम् अयम् आरम्भः इति भाष्यकारैः अत्र लिखितः अस्ति। व्याख्याने हिंदी व्याख्याने अच्छा, पहले भूमा शब्द से तथा आत्म शब्द से जिस प्रकार जीव को समुक्ता जाता है ठीक उसी प्रकार ब्रह्म शब्द से जीव को समझा जावे
इति भवति, तत्र समुक्ता इति नास्ति, समझा इति भवति इति मान्ये, समझा जाता है इति वक्तव्यम्। पूर्वमुद्रणं तत् बहु कालात् प्राक् मुद्रितं पुस्तकमिदं, तस्मात् जीव को समझा जाता है, ठीक उसी प्रकार ब्रह्म शब्द से जीव को समझा जावे। भूमा वाक्य का पहले जो प्राण प्रक्रिया का वर्णन है उसके द्वारा और आत्मवाक्य का पहले जो पति जायादि प्रीति सूचक वर्णन है उसके द्वारा उक्त उक्त स्थान पर जीव ही समझा जाता है। हिंदी व्याख्यानेन अत्र अयं विषयः भाष्यकाराणाम् अभिप्रायः इति ज्ञातुं शक्यते। पूर्वं भूमा इति शब्दः परिगृहीतः किल, तेन च जीवः स्वीकृतः। भूमा शब्दस्य अर्थः जीव इति, ब्रह्म शब्देनापि जीव इत्येव अर्थः वक्तव्यः इति पूर्वपक्षः। कारणं किम् इत्युक्ते, उपनिषदि यो वै भूमा इत्यस्मिन् वाक्यम् इत्यस्याम् उपनिषदि वर्तते, तत्र पूर्वं प्राणप्रक्रिया वर्तते, प्राणविषयकचिन्ता, तदनन्तरं पति जायादि प्रीति ही अपि तत्र विषयभूता वर्तते। कुत्र? उपनिषद्वाक्ये। एवञ्च तत् सूचनया तस्यैव प्रत्ययः अत्रापि भूमशब्देन भवति किल। ये उपनिषदं जानन्ति, उपनिषदम् अधीते, ते सर्वे अत्र पुनः भूमा पदश्रवणेन तद्वाक्यश्रवणेन च तस्य शब्दस्य, भूमा शब्दस्य अर्थः तथैव प्रतीयते। पूर्वमपि पतिजायादि प्रतीतिर्भवति इति जीवस्यैव प्रत्ययः भवति किल अत्रापि ब्रह्मशब्देन। एवं बृहजाति जीव कमलासन शब्दराशिषु अपि ब्रह्मशब्दस्य रूढिरस्ति। एवञ्च अथातो ब्रह्मजिज्ञासा इत्यस्मिन् सूत्रे, आरम्भसूत्रे ब्रह्मशब्देन उक्तरीत्या जीवः स्वीकर्तव्यः इति पूर्वपक्षः भवति। एतादृशभ्रान्तिम् अपनेतुम् आरम्भः इति उच्यते। तैत्तरीयके, नाम तैत्तरीय इति उपनिषदस्ति, तैत्तरीयके भृगुर्वै वारुणिः वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति। अधीहि भगवो ब्रह्म इत्युपक्रम्य पठ्यन्ते। ब्रह्म अधीहि, ब्रह्म अधीहि इत्यत्र ब्रह्मशब्दः अस्ति। एवञ्च एतादृश उपक्रमः दृश्यते। तदनन्तरं यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति तद्ब्रह्म तद्विजिज्ञासस्व इत्यपि वाक्यं श्रूयते। यतो वा इमानि भूतानि जायन्ते, यस्मात् इमानि भूतानि जायन्ते, उत्पत्तिमन्ति, यत्प्रयन्ति अभिसंविशन्ति तद्ब्रह्म विजिज्ञासस्व इति श्रूयते। तत्र यह संशयः भवति। तद्विजिज्ञासस्व इत्यनेन जिज्ञास्यं यदुक्तं ब्रह्मशब्दोक्तं तत् जीवः वा सर्वेश्वरः वा इति विकल्पः, इति संशयः। जिज्ञास्यं ब्रह्म जीवः सर्वेश्वरो वा इति संशयः। तत्रैव उपनिषदि विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यति इत्यपि वर्तते। शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुते
इति तत्रैव जीवेपि ब्रह्मत्वध्येयत्वादि श्रवणात् जीवेपि ब्रह्मत्वं श्रूयते एवं ध्येयत्वं श्रूयते तद्बलात् अदृष्टद्वारा भूतोत्पत्त्यादि हेतुत्व संभवत्वाच्च यतो वा इमानि भूतानि इत्यत्र श्रूयमाण भूतोत्पत्ति नाम भूत जनकत्व रूप हेतुरपि अदृष्टद्वारा यद्यपि जीवे भूतोत्पादकत्वं नास्ति अदृष्टद्वारा भूतोत्पत्त्यादिकमपि जीवे वर्तते इति जीवः अत्र श्रुतः इति स्यात् इति पूर्वपक्षः। एवं पूर्वपक्षे प्राप्ते जिज्ञास्यस्य ब्रह्मणो लक्षणमाह जिज्ञास्य ब्रह्मणः जिज्ञासा विषयीभूतस्य ब्रह्मणः लक्षणं द्वितीयसूत्रेण सूत्रकारः आह किमिति जन्माद्यस्य यतः इति जन्माद्यस्य यतः द्वितीयं सूत्रम् एवञ्च द्वितीयसूत्रस्य एतादृश अवतरणिका भाष्यकारैः प्रदत्ता वर्तते सा अस्माभिः समीचीनतया अवगन्तव्या। जन्माद्यस्य यतः जन्मादि इति प्रतीकं गृहीतं भाष्यकारैः तद्गुणसंविज्ञानबहुव्रीहिणा जन्म स्थिति भंगादि बोध्यते। जन्मादि इत्यनेन जन्म आदि येषां तत् जन्मादि एवञ्च तद्गुणसंविज्ञानबहुव्रीहिणा जन्म स्थिति भंगादि बोध्यते। अस्य चतुर्दश भुवनात्मकस्य इत्यर्थः। सूत्रे जन्मादि अस्य यतः इति पदत्रय सूत्रमिति अभिप्रेत्य अस्य इत्यस्य अर्थवर्णनं कृतं। चतुर्दश भुवनात्मकस्य विरिञ्च्यादि स्थावर अनन्तकर्तृभोक्तृयुक्तस्य नानाविधकर्मफलायतनस्य जीवातर्क्य अतिविचित्ररचनस्य विश्वस्य इत्यर्थः। जन्मादि अस्य इत्यत्र अस्य शब्दस्यैव एतादृश अर्थवर्णनं भाष्यकारैः कृतमस्ति। चतुर्दश भुवनात्मकस्य विश्वस्य विशेषणमेतत्। इदं भुवनं चतुर्दश लोकात्मकम् एवञ्च विश्वस्य चतुर्दश भुवनात्मकता उक्ता। अस्य च विश्वस्य विरिञ्च्यादि स्थावर अनन्तकर्तृभोक्तृयुक्तस्य इत्यपि विशेषणं। विरिञ्च्यादि इत्यत्र विरिञ्चि इत्युक्ते चतुर्मुखः स एव आदिः। तादृश विरिञ्च्यादि स्थावर अनन्तकर्तृभोक्तृयुक्तः अपि युक्त इत्युक्ते सहितः भवति सहितं भवति इदं विश्वम्। कर्तृयुक्तं भोक्तृयुक्तञ्च नानाविध कर्मफल आयतनमपि इदं विश्वम् अस्ति। नानाविध विविध कर्मफल आश्रयम् इत्यर्थः। जीव अतर्क्य अतिविचित्ररचनस्य जीवैः तर्कयितुं न शक्यं तादृश अतर्क्य अतिविचित्ररचनायुक्तम् इदं विश्वम्। तस्मादेव जीवकर्तृकमिति न वक्तुं शक्यते इत्यर्थः। एतादृशस्य विश्वस्य यतः इत्यस्य यस्मात् परात् वा अविचिन्त्यशक्तिकात् स्वयं कर्तादिरूपात् उपादानरूपाच्च जन्मादि भवति तद्ब्रह्म अत्र जिज्ञास्यम् इत्यर्थः। द्वितीयसूत्रस्य एवम् अर्थः वर्ण्यते भाष्यकारैः।
पश्यतु अत्र यतः इत्यस्य यस्मात् इति एकः अर्थः, परात् इत्यपि वा इति लिखितं द्वितीयः अर्थः वर्णितः। एवञ्च अविचिन्त्यशक्तिकात् इति अभिप्रायः तेन स्फुटः। स्वयं कर्तादिरूपात् उपादानरूपाच्च। एवञ्च स्वयं कर्तृरूपः अपि भवति, स एव उपादानरूपोऽपि भवति इति आशयः अनेन वाक्येन ज्ञायते। ब्रह्मणः कर्तृरूपता उपादानरूपता। जन्मादि इत्यस्य पूर्वोक्तरीत्या जन्मस्थितिभङ्गादि भवति इति अध्याहारः। तत् ब्रह्म जिज्ञास्यम् इति अन्वयः पूरितः। पूर्वपक्षस्य उत्तरं किम् उक्तम् इदानीम् इत्युक्ते तस्य विषये भाष्यकाराः एवं वदन्ति। भूमा आत्मशब्दौ व्याप्तिगुणयोगेन भगवति मुख्यवृत्तौ भूमाधिकरणे वाक्यान्वयाधिकरणे च तथैव निर्णेष्यमाणत्वात् ब्रह्मशब्दस्तु निस्सीम अतिशय गुणयोगात् तत्रैव वर्तते। पश्यतु, भूमा आत्मशब्दौ वर्तेते, तौ च शब्दौ व्याप्तिगुणयोगेन भगवति मुख्यवृत्तौ। भूमा इत्यस्य आत्मा इत्यस्यापि प्रवृत्तिनिमित्तं व्याप्तिरूपगुणः। तादृशव्याप्तिरूपगुणयोगः भगवति वर्तते इति मुख्यवृत्त्या भूमात्मशब्दौ आत्मानं वक्ति, भगवन्तं वक्ति। भूमाधिकरणमिति अग्रे वर्तते। ओं भूमा सम्प्रसादादध्युपदेशात् इति सूत्रस्य व्याख्यानावसरे भवति तदधिकरणं भूमाधिकरणमित्येव वर्तते। एवं वाक्यान्वयाधिकरणमित्यपि च वाक्यान्वयाधिकरणे च तथैव निर्णेष्यमाणत्वात्। कस्मिन् विषये निर्णयः? व्याप्तिरूपगुणः भगवति वर्तते, तस्मात् भूमात्मशब्दो भगवति इति निर्णेष्यमाणत्वात् ब्रह्मशब्दस्तु निस्सीम अतिशयगुणयोगात्। ब्रह्मशब्दस्य प्रवृत्तिनिमित्तमपि निस्सीमगुणः। एवञ्च तद्योगात् तत्रैव प्रवर्तते, भगवती एव प्रवर्तते इत्याशयः। अथ कस्मादुच्यते ब्रह्मेति बृहन्तो ह्यस्मिन् गुणाः इति श्रौतनिर्वचनात् अतो अयं तत्रैव मुख्यः। पश्यतु, अथ कस्मादुच्यते ब्रह्मेति। ब्रह्मेति कुतः उच्यते? किं तस्य प्रवृत्तिनिमित्तम् इति जिज्ञासा। बृहन्तो ह्यस्मिन् गुणाः, अस्मिन् गुणाः बृहन्तः, स उच्यते ब्रह्मेति इत्यर्थः तस्य वचनस्य। एवञ्च श्रौतनिर्वचनबलादपि भगवती एव अयं ब्रह्मशब्दः मुख्यः इति अभिप्रायः। ततो अन्यत्र तु तद्गुणांशयोगात् भाक्त एव राजादिवत्। तर्हि जीवे कमलासने जातौ ब्रह्मशब्दः लोके रूढिः अस्ति इति प्रसिद्धिरस्ति किल इत्युक्ते अस्ति, परन्तु तद्गुणांशयोगात्, नाम भगवतः ये गुणाः सन्ति तदंशयोगादेव अन्यत्र भाक्त एव राजादिवत् ब्रह्मशब्दः। भाक्त इत्युक्ते गौणः इत्यर्थः। अमुख्यवृत्त्या ब्रह्मशब्दः राजादिवत् इति उक्तम्। स एव स्वाश्रितवात्सल्य नीरधिः
नीरधिः इत्यस्य समुद्रः इत्यर्थः। तापत्रय एवञ्च स एव स्वाश्रितवात्सल्यनीरधीः नाम वात्सल्यसमुद्रः। स्वाश्रितवात्सल्य इत्युक्ते स्वं ये शरणं गच्छन्ति भक्ताः ते स्वाश्रिताः नाम भक्तवात्सल्यसमुद्रः, भक्तवात्सल्यसागरः इत्यर्थः। भक्तवात्सल्यसागरः तापत्रय विप्लुष्यमाणैः जीवैः निःश्रेयसाय जिज्ञास्यः। तापत्रय विप्लुष्यमाणैः इत्युक्ते आधिभौतिक आध्यात्मिक आधिदैविक रूप तापत्रयैः विप्लुष्यमाणाः जीवाः ये सन्ति नाम नष्टाः खेदिनः जीवाः सन्ति तेषां निःश्रेयसाय जिज्ञास्यः भवति। अतः परब्रह्माभिधानः पुरुषोत्तम एव जिज्ञासा कर्मभूतः। परब्रह्म इति अपरनाम पुरुषोत्तमः एव अत्र जिज्ञासायाः विषयभूतः इत्यर्थः। न च अत्र गुणाध्यासो वक्तुं युक्तः वस्तुतो ब्रह्मत्वप्रसंगात्। जिज्ञासा च ज्ञानेच्छैव ज्ञानञ्च परोक्षापरोक्षरूपं द्विविधं विज्ञाय प्रज्ञां कुर्वीत इति श्रुतेः। तत्र परमेव प्रापकं पूर्वं तु तत्र द्वारमिति स्फुटीभविष्यति इति लिखितमस्ति। अस्य च अभिप्रायः श्वः पाठ्यते।